कुचाञ्चितविपञ्चिकाम् कुटिलकुन्तलालङ्कृताम् कुशेशयैवेशिनीम् कुटिलचित्तविद्वेषिणीम् मदालसगतिप्रियाम् मनसि जारिराजश्रियम् मतङ्गकुलकन्यकाम् मधुरभाषिणीम् आश्रये कुन्तमुकुलाग्रदन्ताम् कुङ्कुमपङ्केन लिप्तकुचभाराम् नीलदेवमम्बाम् अखिलाण्डनायिकाम् वन्दे ओङ्कारपञ्चशुकीम् उपनिषदुध्यानकेलीकलकण्डीम् आगमविपिनमयूरीम् आर्याम् अन्तर्विभावये गौरीम् दयमानदीर्घनयनाम् देशिकरूपेण दर्शिताभ्युदयाम् वामकुचनिहितवीणाम् वरदाम् सङ्गीतमातृकाम् वन्दे श्यामतनुसौकुमार्याम् सौन्दर्यानन्दसम्पदुन्मेषाम् तरुणिमकरुणापूराम् मदजलकल्लोल लोचनाम् वन्दे नकमुकमुकरितवीणानाद रसोस्वादनवनवोल्लासम् मुखमम्बमोदयतु माम् मुग्धाकाटङ्कर मुग्धहसितम् ते सरिगमपदनिरताम् ताम् वीणासङ्क्रान्तकान्तहस्तान्ताम् शान्ताम् मृदुलस्वान्ताम् कुचवरदान्ताम् नमामि शिवकान्ताम् अवटुतटकटितचूली ताटितताली पलाशताटङ्काम् वीणावादनवेळा कम्पितशिरसम् नमामि मातङ्गीम् मणिभङ्गमीचकाङ्गीम् नौमि सिद्धमातङ्गीम् यौवनवनसारङ्गीम् सङ्गीताम्बोरुहाभवभृङ्गीम् वीणारवांशङ्गम् विकचमुकामोदमाधुरीभृङ्गम् करुणापूरतरङ्गम् कलये मातङ्ग कन्यकापाङ्गम् मेचकमासे जनकमित्या दृष्टान्त्यमध्यभागम् ते मातस्वरूपमनिशम् मङ्गलसङ्गीत सौरभम् वन्दे नवरत्नमाल्यमेतद्रचितम् यः पठेत् भक्तियुक्तः स भवेत् वागीश्वर साक्षात्। कालिदासकृतम् नवरत्नमाल्य सम्पूर्णम्।